वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निरुविघ्नं गुरुमे देवा सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुविष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः नमस्ते शारदे देवी काश्मीरपुरवासिनीमहं प्रार्थये नित्यम् विद्यां बुद्धिम् च देहि मे या श्रद्धा धारणामेहा वाग्देवी विधिवल्लभा भक्तज्योहाग्रसदना गुणदायिनी नमामि यामिनी नाथा लेखालङ्कृतकुन्तलां भवानीं भवसन्ताप निरुवापणसुदानदीं भद्रकाल्यै नमो नित्यं सरस्वत्यै नमो नमः वेदवेदाङ्गवेदान्त विद्यास्थानेभ्य एव च ब्रह्मस्वरूपा परमा सनातनी सर्वविद्याधिदेवी या तस्यैवाण्यै नमो नमः यया विना जगत्सर्वम् शश्वज्जीवमृतं भवेत् ज्ञानादिदेवी या तस्यै सरस्वत्यै नमो नमः यया विना जगत् सर्वं मूकमुन्मत्तवत्सदा या देवी वागधिष्ठात्री तस्यै वाण्यै नमो नमः तस्यै वाण्यै नमो नमः